व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकस्य डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। अद्य चौ इति सूत्रस्य समासस्य इति सूत्रस्य च विषये विचारः जायमानो वर्तते। तत्र तावत् चौ इति सूत्रे काशिकाकारः कथयति चौ इति अंचतिः लुप्तनकारः गृह्यते। अर्थात चौ इति पदेन अंच धातु कथं भूतः अंच धातुः यस्य नकारस्य इत संज्ञा वर्तते लुप्त नकारः इत संज्ञायां जातायां तस्य लोपः इति सूत्रेण लोपः भवति इति कृत्वा लुप्त नकारः अत्र अंच धातुः गृह्यते। चौ इति अंचतिः लुप्त नकारः गृह्यते। तस्मिन् परतः पूर्वस्य अन्तः उदात्तः भवति। पूर्वस्य पूर्वभागस्य अन्तः अन्त्य अज्वर्णः उदात्तः भवति इति एतस्य तात्पर्यं वर्तते। यथा अत्र प्रयोगः वर्तते दधीचः दधीचा दधीचे मधूचः मधूचा मधूचे इति। अत्र किं भवति यथा अत्र अयं यः स्वरः चौ इति सूत्रेण विहितः अन्तोदात्तरूपः सः तद्धिते परतः न भवति इति अग्रे तत्र एतस्य विषये विचारः भविष्यति। अत्र एतस्य तात्पर्यं किं वर्तते कृदुत्तरपदप्रकृतिस्वरेण उदात्तस्य अत्र अंच धातोः अकारस्य विभक्तिनिमित्तकः अचः इति लोपः भवति। तात्पर्यम् इदं वर्तते यत् अत्र दधीचः इति अत्र दधिपूर्वक अंच दधि अंचति इति दध्यं दध्यं दध्यञ्चौ दध्यञ्चः दध्यञ्चं दध्यचौ दधीचः एवं रूपेण एतस्य स्वरूपं सिद्ध्यति। दधीचः इति भवति रूपं शश विभक्तौ परे। तत्र शश विभक्तौ परे अत्र किं भवति अत्र एतस्मिन् स्थले अत्र दधि अंचित्यवस्थायाम् अत्र अनितां हल उदाय किंगिति इति सूत्रेण यदा अत्र कित् इङ्गिति परे तस्य लोपः भवति। हलन्तानाम् अनितानाम् उपधायाः नस्य लोपः स्यात् कित् इङ्गिति च। अत्र एवं रीत्या अत्रापि यदा लोपः भवति अनन्तरम् अत्र अचः एकं सूत्रं वर्तते लुप्त नकार संचतेः अकारस्य लोपः भवति तेन एतस्यापि अकारस्य लोपः भवति। अनन्तरं चौ इति अपरं सूत्रं वर्तते यश्च लुप्ताकारनकाराञ्चतेः परौ पूर्वस्य अणः दीर्घः भवति। तत्र दीर्घे सति दधीच अस् इत्यवस्थायां दधीचस् इति भवति। अत्र अंच धातोः प्रतिनिधिर्भवति चकार मात्रं केवलं। तस्मिन् परे अत्र पूर्वपदं भवति दधि इति तद्घटकः यः इकारः
यः चौ इति सूत्रेण तस्य दीर्घत्वं जातं तत्र ईकारः सः उदात्तः भवति अनेन सूत्रेण। तेन दधीचः पश्य इत्यत्र धी घटकः ईकारः एवं दधीचा इत्यत्रापि धी घटकः कारः दधीचे इत्यत्रापि घटकः तत्र ई बार भवति एवं मधु च इत्यत्रापि मधु अंचति इति मधु मध्वं मध्वंचौ मध्वंचः मध्वंचम मन्धचो मधुचः एवं रूपेण सिद्ध्यति। अत्रापि धू घटकः उकारः भवति प्रत्यय स्वर एव अत्र भवति। अत्र प्रत्यय स्वर एव अत्र भवति इत्यस्य किं तात्पर्यम्? यतोहि अत्र कथयति क्षम्यतां तत्र अत्र प्रत्ययस्वरे भवति तत् अन्यत्र वर्तते। अधुना अत्र किम् अस्ति? उदात्त निवृत्ति स्वरोपवादोऽयम्। उदात्त निवृत्ति स्वरस्य अपवादः वर्तते। तो तेन अत्र अग्रे तत्र वार्तिकम् एकं वर्तते चावतद्धिते इति वक्तव्यम्। अर्थात् चौ परे यः स्वरः स तद्धिते परतः न भवति इत्यर्थः। अन्यथा यः अनुदात्तः प्रत्ययः दधीचः पश्य इत्यत्र अत्र प्रत्ययः दधीचः घटकः या चकार घटकः अकारः सः अनुदात्तः। यतो हि अनुदात्तौ सुपितो तेन शश घटकः अकारः ngस घटकः अकारः टा घटकः अकारः आकारः गें घटकः एकारः एते सर्वे इति कृत्वा एवम् उच्यते सः प्रत्ययः दधीचः पश्य इत्यत्र उदात्त निवृत्ति स्वरं बाधते। तेन दधीचः इत्यादौ प्रत्यय स्वरमपि सति शिष्टः स्वरो बाधेत तस्मात् अतद्धिते इति वक्तव्यम् एतस्य कथनस्य आशयः। अस्मिंश्च सति उदात्त निवृत्ति स्वरस्य अपवादः भवति इत्येवम् उक्तमस्ति। तो इत्थम् अत्र दाधीचः माधूचः इत्यत्र अत्र तद्धित परे एतस्य प्रवृत्तिर् न भवति। तेन प्रत्यय स्वरः एव अर्थात् प्रत्ययः यः जातः अण प्रत्ययः तस्यैव स्वरः अत्र भवति। अत्र दधि घटकः ईकारः उदात्तः न भवति चौ इति सूत्रेण एतस्य तात्पर्यम् एवं भूतम् अत्र प्रकटितवान् काशिकाकारः। अधुना वयं पश्यामः भाष्ये कीदृशः विचारः चौ इति सूत्रे वर्तते। अत्र भाष्यकारोऽपि कथयति चोरतद्धिते अर्थात् चूस्वरः अतद्धिते इति वक्तव्यम्। तद्धिते प्रत्यय परे चौ इति सूत्रेण प्राप्तः स्वरः न भवति इति तात्पर्यं वर्तते। तेन दाधीचः माधूचः यथा पूर्वमुक्तम् सः अत्र न भवति। कथमिति? चोरतद्धिते इति निषेधात्। तेन अत्र यः अणप्रत्ययः तद् घटकः अकारः उदात्तः भवति परिशेषात् एवं रूपेण अत्र विचारः सञ्जातः। प्रश्नः भवति चोरतद्धिते इति स्वरूपं चौ इति सूत्रेण नैव गम्यते। तर्हि यत् भवान् कथयति अतद्धिते प्रत्यये परे चौ इति सूत्रेण पूर्व पदस्य अन्त्यः उदात्तः न भवति इत्युच्यते चेत् तर्हि चोरतद्धिते इति वार्तिकं करणीयम्। अर्थात् वचनं तत्र तथा भूतं करणीयं भवति। अतएव अत्र भाष्यकारः कथयति तत्तर्हि वक्तव्यम् उच्यते न वक्तव्यम्। तर्हि कथं नात्र स्यात्? चौ इति सूत्रस्य तु प्राप्तिरस्त्येव। तदा उच्यते प्रत्ययस्वरः अत्र बाधकः भविष्यति। यतो हि सतिशिष्टस्वरः प्रत्ययस्वरः भवति। अतः सतिशिष्टस्वरत्वात् अनुदात्तं पदमेकवरजम् इति सूत्रेण अत्र सतिशिष्टस्वरो बलीयान् इति परिभाषया च अत्र प्रत्ययस्वरः चौ इति सूत्रेण प्राप्तं स्वरं बाधते। तेन वचनं विनैव अत्र प्रत्ययस्वरः स्यात् चौ इति सूत्रेण प्राप्तः स्वरः न भवेत् इति एवम् उच्यते।
अर्थात यत्र अनुदात्तः प्रत्ययः स चुस्वरस्य अवकाशः दधीचः दधीचा इत्यत्र भवति तर्हि तम अत्र अवादत्वात् प्रवाद प्रत्ययस्वरः भवति इति तात्पर्यं वर्तते। अत्र नागेशास्त्र कथयति शब्द पर विप्रतिषेधात् बाधकत्वम्, अर्थात शब्द पर विप्रतिषेधात् अत्र एतस्य बाधकत्वं भविष्यति। अग्रे तावत् एतद्विषये अपरं समाधानं प्रस्तौति भाष्यकारः। स्थानान्तरप्राप्तश्चुस्वरः प्रत्ययस्वरस्य अपवादः। स्थानान्तरप्राप्तः चुस्वरः, स्थानान्तरप्राप्तः इत्युक्ते अपवादस्थानं प्राप्तः बलवान् वर्तते चुस्वरः, यतोहि प्रत्ययस्वरं प्रवाद्य तस्य प्रवृत्तिः भवति इति कृत्वा अत्र प्रत्ययस्वरं प्रवाद्य अस्त्र स्थानान्तरप्राप्तः चुस्वरः अत्र स्यात्। तत् कथं भवान् कथयति? प्रत्ययस्वरस्य अपवादः अत्र अनुदात्तौ सुप्पितौ इति सूत्रं वर्तते। अनुदात्तौ सुप्पितौ इत्येतस्य उदात्तनिवृत्तिस्वरः अत्र भवति। उदात्तनिवृत्तिस्वरस्य चुस्वरः अत्र तस्य अपवादः भवति। तो स यथैव उदात्तनिवृत्तिस्वरं बाधते एवं प्रत्ययस्वरमपि बाधेत। तो हि अयं क्रमः वर्तते। प्रत्ययस्वरः प्राप्नोति पूर्वं तं तत्र अवादत्वात् बाधते अनुदात्तौ सुप्पितौ इति सूत्रम्। अनुदात्तौ सुप्पितौ इत्यस्य प्राप्तस्य अनुदात्तस्वरस्यापि बाधकः भवति उदात्तनिवृत्तिस्वरः। उदात्तनिवृत्तिस्वरस्य बाधकः भवति चुस्वरः। तो स यथा चुस्वरः अत्र उदात्तनिवृत्तिं स्वरं बाधते एवं प्रत्ययस्वरमपि बाधेत् इति तात्पर्यम्। कारणं किं भवति? अपवादः सर्वथा बलीयान् भवति। अतः अत्र वादत्वात् प्रबाध्य अत्र भवति चुस्वर एव। कथं भवान् कथयति प्रत्ययस्वरः चुस्वरं बाधेत? तदा उच्यते अत्र नात्रोदात्तनिवृत्तिस्वरः प्राप्नोति। जय श्री राम। अत्र अंचतिः अयं धातुः वर्तते। अतः अत्र उदात्तनिवृत्तिस्वरस्य प्राप्तिरत्र न भवति। एतद्विषये अत्र किञ्चित् चिन्तनीयं भवति। यत् अत्र एतद्विषये तत्र उदात्तनिवृत्तिस्वरः तस्य किं तात्पर्यम्? अनुदात्तस्य च यत्रोदात्तलोपः, अयम् उदात्तनिवृत्तिस्वरस्य विधायकः अयं शास्त्रविशेषः। यस्मिन् अनुदात्ते परे उदात्तः लुप्यते तस्य अनुदात्तस्य उदात्तः भवति। एवं एतस्य सूत्रस्य स्वरूपं वर्तते। भाष्यकारः कथयति नात्र उदात्तनिवृत्तिस्वरः प्राप्नोति, अर्थात् अनुदात्तस्य च यत्रोदात्तलोपः इति सूत्रेण अत्र स्वरविधानो न भवति। किं कारणं? नगोषन् साववर्ण इति प्रतिषेधात्। अत्र एतद् यत् सूत्रम् अत्र न गोष्वन् साववर्ण इति सूत्रं किं कथयति इति तावद् वयम् अत्र विचारयामः। अत्र न गोष्वन् इति सूत्रं तावत् अत्र
नगोष्वन् साववर्ण राडं कृङ्कृद्भ्यः इति सूत्रस्य रूपं भवति। अर्थात् गो श्वन् प्रभृतयः एभ्यः अत्र षट्चतुर्भ्यो हलादिः न्यासछन्दसि बहुलम् इत्यादि सूत्रैः यत् कार्यं वर्तते तत् अत्र न भवति। तेन गवां शता गोभ्यो गातुः सुनश्चिच्छेषम् अत्र एतत् न भवति। कुत्र एतस्य प्रवृत्तिर्भवति? यः गोशब्दः श्वनशब्दः सुविभक्तौ परे यः अवर्णान्तः एभ्यः अत्र न भवति। एवं नगोषन् साववर्ण राडं कृङ्कृद्भ्यः इति यत् सूत्रं वर्तते तस्य अत्र प्रवृत्तिर्न भवति, एतेन प्रतिषेधः भवति। अत्र यतोहि अत्र अंच धातुरेव उपात्तः वर्तते। अंचरि धातुरे तत्र नाञ्चे पूजायाम् इति प्रतिषिद्ध न लोपः किन्नन्तः अत्र अंच धातुः वर्तते। तेन अत्र तादृशः विचारः अत्र जातः वर्तते। अतः अत्र एतस्य प्रवृत्तिर्न स्यात् इत्थम् अत्र प्रतिपाद्यते। अत्र एतद्विषये अंचतिर्धातुरेवेति प्रतीकमादाय नागेशः कथयति। प्रतीचो बाहून् इत्यादि छान्दसं बोध्यम् अंचेश्छन्दसि वा इत्यनेन वा सिद्धम् अत्र अनेन सूत्रेण भवति, किन्तु अंचेश्छन्दसि सूत्रेण अत्र कार्यं जायते। अंचेश्छन्द इत्यस्य अपवादः अत्र भाष्याशयः। एवञ्च अस्य कमपि प्रति नापवादत्वम् इति प्रत्ययस्वरापवादत्वाभावेन स एव अस्य बाधकः भविष्यति इति तात्पर्यम्। तात्पर्यम् अत्र किमस्ति? अत्र नोदात्तनिवृत्तिस्वरस्येदा प्राप्तिर्न भवति तदा तं प्रवाद्य चौ इति स्वरस्य प्रवृत्तिर्न भवति इति कृत्वा यदा चौ इति सूत्रम् उदात्तनिवृत्तिस्वरं न बाधते अप्रवृत्तत्वात् तर्हि प्रत्ययस्वरस्यापि बाधकः न स्यात्। फलतः अत्र प्रत्ययस्वरः चौ इति सूत्रं प्रवाद्य भवति, तेन न कश्चन दोषः इति प्रतिपादितवान् भाष्यकारः। एतद्विषये उच्यते नैष उदात्तनिवृत्तिस्वरस्य प्रतिषेधः। अत्र उदात्तनिवृत्तिस्वरस्य प्रतिषेधः न भवति। कस्य? तर्हि तृतीयादिस्वरस्य निवृत्तिर्भवति। अर्थात् न गोषन् इत्यत्र सावेकाचः इति सूत्रस्य तृतीयादिर् सावेकाचः तृतीयादिर्भक्तिः इति इत्यादि विषयग्रहणम् अत्र नु वर्तते। तेन सावेकाचस्तृतीयादिर्भक्तिः इति विषये एव एगो न गोष्वन् साववर्ण इति सूत्रस्य प्रवृत्तिः भवति। तेन दधीचः मधूचः इत्यत्र एतस्य प्रवृत्तिर्न भवति। दधीचा दधीचे इत्यत्र तु प्रवृत्तिः भवितुम् अर्हति इति एतस्य तात्पर्यम् अत्र एतैः अत्र भाष्यकारैः अत्र प्रतिपादितं। तत्र उच्यते यत्र तर्हि तृतीयादिस्वरः नास्ति, दधीचः पश्चात् द्वितीया विभक्तिः वर्तते, तत्र किं स्यात्? अर्थात् तत्र एतस्य प्रवृत्तिर्भविष्यति। अर्थात् तत्र उदात्तनिवृत्तिस्वरस्य अत्र प्राप्तिः स्यात्। यदा उदात्तनिवृत्तिस्वरः प्रवर्तेत तदा तं प्रबाध्य चुस्वरस्य प्रवृत्तिर्भवति। तथा चुत्स्वरः यथैव उदात्तनिवृत्तिस्वरं बाधते तथैव अत्र प्रत्ययस्वरमपि बाधेत। एवं तात्पर्यम् एतस्य जायते। अग्रे तावत् उच्यते एवं तर्हि न तृतीयादिलक्षणस्य प्रतिषेधं शेष्मः किं तर्हि येन केनचित् लक्षणेन प्राप्तस्य विभक्तिस्वरस्य प्रतिषेधं यदि विभक्तिस्वरस्य प्रतिषेधः वृक्षवान् प्रक्षवान् अत्र न प्राप्नोति एवं प्रतिपादयति। तात्पर्यं किमस्ति? एवं तर्हि न तृतीयादिलक्षणस्य प्रतिषेधं शेष्मः। तात्पर्यं किमस्ति? अत्र वयं तृतीयात् अर्थात् सावेकाचस्तृतीयादिर्भक्तिः एतस्य लक्षणस्य यत् स्वरूपं तस्य प्रतिषेधं शेष्मः। अर्थात् तस्य प्रतिषेधम् अत्र वयं स्वीकुर्मः। तेन किं स्यात्? किं तर्हि
न तृतीया लक्षण प्रतिषेधम तस्य लक्षण से प्रतिषेधम वयं न शेषमा अर्थात न स्वीकुर्मः तस्य शासनम न कुर्मः तो किम तरी येन कि लक्षण प्राप्त से विभक्ति स्वर से प्रतिषेधम येन किंचित लक्षण से प्राप्त से विभक्ति स्वर से अर्थात विभक्ति स्वर से बाधकानि यानि लक्षणानि तेषां सर्वेषां लक्षणानां प्रतिषेधः उच्यते यदि विभक्ति स्वर से प्रतिषेधः उच्यते भगवान तर्हि वृक्षवान अत्र न प्राप्नोति यो वृक्षवान इत्यत्र मतुपः विभक्तित्वाभावात् प्रतिषेधाभावे ह्रस्वनुड्भ्यां मतुप इति मतुपः उदात्तत्वं प्राप्नोति एवं वेतस्वान् इत्यत्रापि तथैव स्यात् तो अत्रापि प्राप्नुयात् उच्यते मतुप ग्रहणमपि प्रकृतम् अनुवर्तते विभक्ति स्वर से वृक्षवान इत्यत्र न प्राप्नोति भवान् विभक्ति स्वर से प्रतिषेधः अत्र न प्राप्नोति भवान् कथयति तो मतुप ग्रहणमपि प्रकृतम् अनुवर्तते अर्थात प्रकृतं महत् ग्रहणमपि वर्तते क्व प्रकृतम् अनुवर्तते ह्रस्वनुड्भ्यां मतुप इति सूत्रे अनुवर्तते यदि तत् अनुवर्तते वेतस्वान् अत्रापि प्राप्नोति यतो हि अत्रापि मतुप प्रत्ययः वर्तते उच्यते मतुप ग्रहणम् अनुवर्तते डमतुश्चैषः अत्र मतुप ग्रहणम् अनुवर्तते ह्रस्वनुड्भ्यां मतुप इत्यत्र मतुप नास्ति अपि डमतुप अस्ति अर्थात् डित् वर्तते डित्वात् टेर् लोपः भवति इति तात्पर्यम् अत्र वदति भाष्यकारः यदि तर्हि मतुपः ग्रहणे डमतुपः ग्रहणं न भवति मतुप ग्रहणे मतुपः डमतुप ग्रहणे न ग्रहणं न भवति तर्हि वेतस्वान् इत्यत्र वत्वं न प्राप्नोति यतो हि यदा मतुप ग्रहणेन डमतुप प्रत्ययस्य ग्रहणं न भवति तर्हि वेतस्वान् इत्यत्र मादुर्धायस्य मतोर्वयवादिभ्यः इति सूत्रेण कथं मतुपः मकारस्य अत्र वकारः स्यात् तेन वेतस्वान् इति रूपस्य सिद्धिरेव न स्यात् अत्र अयं दोषः अत्र आगमिष्यति तदा उच्यते सामान्य ग्रहणं वत्वे अर्थात वत्व विषये सामान्य मतु समेषां ग्रहणं भवति किन्तु अन्यत्र न भवति न पुनः विशिष्टस्य ग्रहणम् अन्यत्र विशिष्टस्य ग्रहणं न भवति यत्र तर्हि विभक्तिर्नास्ति दधीचि यत्र विभक्तिर्नास्ति तत्र किं यथा दधीचि अत्र दध्यं शब्दात् दध्यञ्च शब्दात् अत्र ङी प्रत्यय कृते दधीचि इति रूपं भवति अत्र तु विभक्तिर्नास्ति तर्हि अत्र कथं स्वरस्य उपस्थितिः स्यात् इति अयं तत्र प्रश्नः उत्थापितः भगवता भाष्यकारेण तदा उच्यते यदि पुनः अयम् उदात्तनिर्वृत्त स्वरस्य प्रतिषेधः विज्ञायेत अर्थात् अनुदात्त यत्रोदात्त लोपः इति उदात्तनिर्वृत्त स्वरस्य प्रतिषेधः विज्ञायेत तदा तथा भवितुमर्हति जते नैव शक्यं कथं शक्यं नास्ति इहाय प्रसज्येत कुमारी कुमारी इत्यत्र कुमार शब्दात् अत्र कुमारी भवति कुमारत्व वयो विशिष्टा स्त्री कुमारी इति वदति वयसि प्रथम इति सूत्रेण अत्र प्रत्ययः प्रवर्तते तदा उच्यते सतिशिष्टः खल्वपि च्युत्स्वरः तदीचि इत्यत्र सतिशिष्टस्वरः खल्वपि च्युत्स्वरः भवति कथं चौ इत्युच्यते यत्र अस्यैतद् रूपं तत्रैव प्रवर्तते अत्र चौ इति रूपं कुत्र भवति क्वचास्य एतद् रूपम् उच्यते यजादौ असर्वनाम स्थाने अभिनिर्वृत्ते नकार लोपे अकार लोपे च अर्थात यकारादि अजादि सर्वनाम स्थान वृत्ते भिन्ने प्रत्यये परे नकारस्य लोपे सति नकार लोपे अकार लोपे च अच्छा हि सूत्रेण यदा अकारस्यापि लोपः भवति तदा चौ इति सूत्रस्य प्रवृत्तिर्जायते तस्मात् अत्र उच्यते तस्मात् सुष्ठु उच्यते चोरतद्धितः अर्थात अदत्तिते प्रत्यये परे एव चौ इति सूत्रेण कार्यं भवति अतः चोरतद्धिते इति यत् वार्तिकं तत् अस्माभिः करणीयमेव तद् विना कार्यं न भवितुमर्हति इति एवम् अत्र स्थितिः भवति अत्र यत् उक्तम् अत्र यत् अत्र सतिशिष्टः स्वरः खल्वपि च्युत्स्वरः एतस्य किं तात्पर्यम् अर्थात यदा
दधीचः इति उच्यते तथा दधि इति शब्दः अंच इति धातुः अस इति अत्र प्रत्ययः अनन्तरम् अ इति अण प्रत्यय दाधीचः माधूचः इत्यत्र इदं भवितव्यम्। तो अत्र अंतरंगान विधीन् बहिरंगो लुगुबाधिते इति लुङ् निमित्तं च इति पूर्वं तद्धितः पश्चात् अचः इति अल्लोपः अनन्तरं सर्वस्य अनन्तरम् अत्र भवति अचः इति लोपे सति चौ इति सूत्रेण दीर्घः अनन्तरं चौ इति सूत्रेण स्वरः तर्हि सतिशिष्टस्वरः च्युतस्वरः एव भवति एवम् अत्र वक्तव्यम्। तो इत्थं महान् विचारः तस्मिन् सूत्रे भगवता भाष्यकारेण अत्र विहितः। अग्रे तावत् सूत्रं वर्तते समासस्य। समासस्य इति सूत्रविषये अत्र प्रतिपादयति काशिकाकारः समासस्य अन्तः उदात्तः भवति। समासस्य यः समस्त शब्दः वर्तते कस्मिन्नपि समासे अव्ययीभावस्तत्र सामान्यः समासो वा स्यात् सः सुपा इति सूत्रेण विहितः अथवा अव्ययीभावसमासः स्यात् तत्पुरुषो वा स्यात् बहुव्रीहिर्वा स्यात् द्वन्द्वो वा स्यात् सर्वेपि ये समासाः तेषां यः अन्तः सः उदात्तः भवति इति एतस्य सूत्रस्य तात्पर्यं वर्तते। समासस्य अन्तः उदात्तः भवति यथा राजपुरुषः ब्राह्मणकम्बलः कन्यास्वनः पटः शब्दः नदीघोषः राजपृषत् ब्राह्मणसमिति एते सर्वे शब्दाः अत्र सर्वत्र षष्ठी समासः वर्तते। षष्ठी तत्पुरुष समासः राज्ञः पुरुषः ब्राह्मणस्य कम्बलः कन्यायाः स्वनः पटहस्य शब्दः नद्याः घोषः राज्ञः पृषत् ब्राह्मणानां समिति सर्वत्र षष्ठी तत्पुरुष समासः भवति। एवं अत्र अग्रेपि एकं वार्तिकमपि दर्शितं काशिकाकारेण स्वरविधौ व्यञ्जनम् अविद्यमानवत् हलन्तेपि अन्तोदात्तत्वं भवति नानापदस्वरस्य अपवादः। तो एवं रूपेण काशिका ग्रन्थे एतस्य सूत्रस्य विषये अत्र उक्तं वर्तते। पश्यामस्तावत् वयं भाष्यग्रन्थं भाष्यकारः एतद्विषये किं वक्ति। भाष्यकारः कथयति समासान्तोदात्तत्वे व्यञ्जनान्तेषूपसंख्यानम् अर्थात समासस्य अन्तोदात्तत्वे व्यञ्जनान्तेषु उपसंख्यानं कर्तव्यम् अर्थात व्यञ्जनान्तः कश्चन शब्दः स्यात् तत्रापि अन्तोदात्तता भवेत् एवं रीत्या किमपि वचनं करणीयम्। समासान्तोदात्तत्वे व्यञ्जनान्तेषु उपसंख्यानं करणीयम् यथार्थ राजदृशत् राज ब्राह्मण समिति अत्र। तो व्यञ्जनान्तेषु इति विषये उच्चैरुदात्तः इत्यत्र अचः इत्यनुवर्तमानात् अजन्तस्य समासस्य अन्तोदात्तत्व विधानात् हलन्तस्य न प्राप्नोति इति धिया एतत् कथनं वर्तते। यतो हि उदात्त धर्मः अचः भवति अन्तः उदात्तः भवति इत्युक्ते तत्र उदात्तत्वं व्यञ्जनस्य कथं भवितुमर्हति क्योंकि उदात्तधर्मः अजधर्मः वर्तते। अतः समासान्तोदात्तत्वे व्यञ्जनान्तेषु उपसंख्यानं करणीयम् इति कथनं वर्तते। अग्रे तावत् अपरं वार्तिकं वर्तते हलस्वर प्राप्तौ वा व्यञ्जनम् अविद्यमानवत् अथवा हलस्वर प्राप्तौ व्यञ्जनम् अविद्यमान भवति इत्येषा परिभाषा कर्तव्या। अर्थात एषा परिभाषा करणीया यत् हलस्वर प्राप्तौ यदा हलः स्वरस्य प्राप्तिर्भवति तदा व्यञ्जनस्य अविद्यमानत्वं भवति यः अच वर्तते तस्यैव उदात्तादिस्वराः भवन्ति इति तात्पर्यं वर्तते। इत्येषा परिभाषा करणीया। प्रश्नः भवति किमर्थम् इदम् उभयम् उच्यते। उभयं भवान् कथयति किमर्थम् इदम् उभयम् उच्यते। न हलस्वर प्राप्तौ अविद्यमानवत् इत्येव उच्यते। न हलस्वर प्राप्तौ अविद्यमानवत्
हल स्वर प्राप्त हल स्वर प्राप्त हलः स्वर प्राप्त्य भावात् तेषाम् अविद्यमानवत्वं भवति इत्येवं कथनीयम्। अर्थात् स्वर प्राप्तौ व्यञ्जनम् अविद्यमान भवति। अत्र एवं अत्र उभयम् उच्यते। किमर्थम् उभयम् उच्यते? न हल स्वर प्राप्तौ अविद्यमान भवति, हल स्वर प्राप्तौ तत्र अविद्यमानवत् न भवति, अथवा स्वर प्राप्तौ व्यञ्जनम् अविद्यमान भवति। किमत्र करणीयम्? उच्यते उभयमपि करणीयम्। द्विर्बद्धं सुबद्धं भवति। हलः एव प्रकृतत्वात् अविद्यमानत्वं विज्ञास्यते, प्रकृतत्वात् व्यञ्जनस्यैव प्राप्तिः प्रत्येष्यते इति कृत्वा अत्र द्विर्बद्धं उभयोपादाने स्पष्टावगतिर्भवति। एतं द्विबद्धं सुबद्धं भवति, उभयो उपसंख्यानं करणीयम् इति भाष्यकारः अत्र प्रतिपादयति। पुनः अत्र विचारः भवति, यदि हलस्वर प्राप्तो व्यञ्जनम् अविद्यमानवत् भवति इत्युच्यते, दधि उदात्तानुदात्तः स्वरितः इति स्वरितत्वं न प्राप्नोति। अत्र उदात्तात् परः यः अनुदात्तः सः उदात्त स्वरितः भवति। अत्र दधि इत्यत्र यतो दधि इत्यत्र दधि शब्दः अत्र आद्युदात्तः वर्तते। अतः आद्युदात्तत्वात् द घटकः अकारः उदात्तः भवति, धी घटकः इकारः अनुदात्तः भवति। उदात्तात् परः यः अनुदात्तः सः स्वरितः भवति इति कृत्वा धी घटकः इकारः स्वरितः स्यात्। तर्हि अत्र स्वरितत्वं न प्राप्नोति। व्यञ्जनस्य अविद्यमानवद्भावात् हलस्वर प्राप्तो व्यञ्जनम् अविद्यमान भवति इत्युच्यते। दधि उदात्तानुदात्त स्वरित इति स्वरितत्वं न प्राप्नोति। कथं? मध्ये हलः व्यवधानस्य सत्त्वात् उदात्ताश्च स्वरविधौ व्यञ्जन अविद्यमानवद् भवति इत्येषा परिभाषा कर्तव्या। एवं रीत्या उदात्तात् परः स्वरविधौ व्यञ्जनम् अविद्यमानवद् भवति इत्येषा परिभाषा करणीया। हलस्वर प्राप्त्यभावात् अत्र धकारस्य व्यवधायकत्वात् इति विषये अत्र उच्यते। अत्र उदात्ताच्च स्वरितविधौ स्वरितविधान विषये व्यञ्जनम् अविद्यमान भवति। अर्थात् अत्र धकारस्य व्यवधानम् अत्र नैवं भवति। प्रश्नः भवति, भवान् अत्र स्वरविधौ व्यञ्जनं विद्यमानवत् एतेषा परिभाषा स्वीकृता, तर्हि एतस्याः परिभाषायाः कानि प्रयोजनानि इत्यपि जिज्ञासा भवति। कानि एतस्याः परिभाषायाः प्रयोजनानि? तदा उच्यते प्रयोजनं लिदाद्युदात्तान्तोदात्तविधयः। अर्थात लिति तो लित्यति प्रत्ययात् पूर्वम् उदात्तं भवति लिति इति सूत्रेण। तेन इहैव स्यात् भौरिकी विधं चिकीर्षकः इत्यत्र न स्यात्। तो भौरिकी विधम् अत्र किमस्ति? भौरिकीणां विषयः देशः इति विषये अत्र भौरिक्याद्यैषु कार्यादिभ्यो विधल भक्तलौ इति सूत्रं वर्तते। तेन भौरिकी शब्दात् एवं अत्र भौलिकी शब्दात् अत्र विधल प्रत्ययः भवति। विधल प्रत्ययः अत्र लित वर्तते। तेन भौलिकी विधम् अत्र किं भवति? अत्र प्रत्ययात् पूर्वम् उदात्तं भवति लिति इति सूत्रेण। जिगीर्षकः इत्यत्र न स्यात्। अत्र कथम्? अत्र व्यवधानं भवति रेफस्य षकारस्य च। भौरिकी विधम् इत्यत्र किमस्ति? अत्र भौरिकी इति की घटकस्य इकारस्य अनन्तरं विधम् इत्यत्र वर्तते। अतः अत्र तु भवत्मरे अन्यत्र न स्यात्। एवं इनित्यादिर्नित्यम् इति सूत्रणम् इति नित् प्रत्यये परे तत्र आदिः उदात्तः भवति।
तो अत्र ऐचुम्बिकायिनिः आग्निवेश्यः गार्ग्यः इत्यत्र तु स्यात्। कथम् ऐचुम्बिकायिनी इत्यत्र किं भवति? अत्र प्राचाम् अवृद्धात् फित् बहुलम् इत्यनेन फिन् प्रत्ययः भवति। तेन अत्र ऐचुम्बक शब्दात् फिन् प्रत्यये तो चुम्बकत् इत्यस्यात् परः अत्र आयन घटकः आकारः भवति, सः उदात्तः भवति। आग्निवेशात्यत्र गर्गादिभ्यो इत्यनेन यः प्रत्ययः इति वर्तते। तो ऐचुम्बकायिनिः इति प्रयोगः तावत् नकार इति संज्ञकस्य प्रत्ययस्य उदाहरणं भवति। आग्निवेश इति यकार इति संज्ञकस्य प्रयोजनं भवति। कृति इत्यत्र तु न स्यात्, अत्र तकारस्य व्यवहारः। एवं धातोरन्तः उदात्तः भवति, धातुः इति सूत्रेण। यैव स्यात् ऊर्णौति, अत्र ऊर्णो इत्यस्मात् ति इति वर्तते, सः उदात्तः भवति। पचत् इत्यत्र न स्यात्, मध्ये अकारस्य व्यवधानः भवति। तो एवं स्थितिः वर्तते। इदं तावत् अयुक्तम्। एतानि यानि उदाहरणानि दत्तानि तेषां समीक्षणं करोति भाष्यकारः। कथयति इदं तावत् अयुक्तं यदुच्यते हलस्वर प्राप्तो व्यञ्जनम् अविद्यमान भवति इति कथनमेव अयुक्तं वर्तते। कथं हलो नाम स्वर प्राप्ति स्यात्? किं हलः स्वर प्राप्ति भवितुमर्हति? यदा भवितुमर्हति तदा अत्र व्यञ्जनम् अविद्यमान भवति कथनीयम्। किन्तु हलः उदात्तादि स्वराणां प्राप्तिरेव नास्ति। प्राप्तौ सत्यां नियमनं यदा प्राप्तिरेव नास्ति, यतोहि पूर्वम् उक्तम् अस्माभिः उदात्तादि ये स्वराः सन्ति ते अज धर्माः वर्तन्ते, न तु हलां धर्माः। अतः हलः प्राप्तिरेव नास्ति। कथं हलः नाम स्वर प्राप्ति स्यात्? तच्चापि बुर्वता उदात्ताच्च स्वर विधौ इति वक्तव्यम्। उदात्ताच्च स्वर विधौ इति वक्तव्यम्। तथा अनुदात्तादेः अन्तोदात्ता च यदुच्यते तद्व्यञ्जनादेः व्यञ्जनान्ताच्च न प्राप्नोति। अर्थात् उदात्तात् यत्र स्वर विधानं भवति तत्र व्यञ्जनम् अविद्यमान भवति। अनुदात्तात् परः अनुदात्तादेः यः वर्तते अथवा अन्तोदात्तः यः वर्तते, तस्मात् यदुच्यते तद्व्यञ्जनादेः, व्यञ्जनादि यः शब्दः व्यञ्जनान्तो वा शब्दः तत्र न प्राप्नोति। यदि पुनः स्वरविधौ व्यञ्जनम् अविद्यमान भवति इत्युच्यते तर्हि कः दोषः? उच्यते अथ स्वरविधौ व्यञ्जनम् अविद्यमानवत् भवति इत्युच्यमाने अनुदात्तादेः अन्तोदात्ता च यदुच्यते तत् किं सिद्धं भवति? व्यञ्जनादेः व्यञ्जनान्ता च किं भवति? अर्थात् किमपि न भवति स्वरसिद्धिः। तदा उच्यते बाढं सिद्धं। भवान् कथयति शोभनं, किन्तु कथं शोभनं? स्वरविधि इति सर्वविभक्त्यन्तः समासः। स्वरविधि इति शब्दे स्वरेण विधि स्वरविधि, अर्थात् स्वरं तत्र स्वरेण विधि, स्वरेण विधि स्वरविधि, स्वरस्य विधि स्वरविधि, स्वरतः विधि, स्वरतः अर्थात् स्वरात् विधि स्वरविधि। एवं अत्र सर्वविभक्त्यन्तः समासः अत्र भवति। तेन अत्र सर्वत्र कार्यं भवितुम् अर्हति स्वरविधि कथने। उच्यते नैवं शक्यम् एवं स्वीकारे अन्यत्र दोषः स्यात्। कुत्र दोषः स्यात्? इह दोषः स्यात् उदाश्रितवान् घोषः विद्वत्वान् बलाहकः अत्र ह्रस्वनिपुणः मतु इत्यनेन स्वरः प्रसज्येत। अत्र मतु स्वरस्य प्राप्तिः अत्र भवितुमर्हति। तर्हि किं करणीयम्? उच्यते एतद्विषये अस्तु तर्हि हलस्वर प्राप्तो व्यञ्जनम् अविद्यमान भवति। हलस्वर प्राप्तौ व्यञ्जनम् अविद्यमानवत् भवति इति स्वीक्रियते। ननु चोक्तं कथं हि हलो नाम स्वर प्राप्ति स्यात् इति भवानेव पूर्वं कथितवान्। उच्यते उच्चैरुदात्तः नीचौरति इत्यत्र षष्ठी निर्दिष्टम् अजग्रहणं निवृत्तं। षष्ठी निर्दिष्टम् अत्र अजग्रहणं निवृत्तं भवति। तस्मिन् निवृत्ते हलोपि स्वर प्राप्तिः भवितुमर्हति। यद्यप्युच्यते उदात्ता च स्वरित विधौ इति वक्तव्यम्,
तदपि न वक्तव्यं। कथं नेदं पारिभाषिकस्य अनुदात्तस्य ग्रहणं किं तर्हि अन्वर्थग्रहणम् अत्र अनुदात्तम् अविद्यमानोदात्तम् अनुदात्तम् अर्थात् अनुदात्तशब्दस्य अनुदात्तस्वरस्य ग्रहणं नास्ति अत्र। कस्य यत्र अनुदात्तस्वरः नास्ति तस्य ग्रहणं भवति। अविद्यमानोदात्तम् अविद्यमानः उदात्तः यस्मिन् तत् अनुदात्तम् एवम् अत्र अर्थः करणीयः। तेन उदात्तात् अनुदात्तस्य स्वरितः भवति इति तात्पर्यं जायते। यद्यप्युच्यते अनुदात्तादेः अन्तोदात्ता च यदुच्यते तद्व्यञ्जनानेः व्यञ्जनान्ताच्च न प्राप्नोति इति भवतः यत्कथनं तस्य समाधानं कथं स्यात्? उच्यते आचार्यप्रवृत्तिर्ज्ञापयति। आचार्यो नाम आचार्यः। अत्र आचार्यपदेन कस्य ग्रहणं स्यात्? तो आचार्यप्रवृत्तिर्ज्ञापयति तत्र सिद्धं तद्भवति व्यञ्जनादेः व्यञ्जनान्ता चेति यदयं नोत्तरपदेनुदात्तादा वित्युक्ता अपृथिवीरुद्रमन्थिषु इति प्रतिषेधं शास्ति। तात्पर्यं किमस्ति? अत्र एवं विचारः प्रवर्तते यत् आचार्यो नाम स्वयं भगवान् पाणिनिः स एव अत्र आचार्यपदेन गृह्यते। तत्र स एव कृत्यति नोत्तरपदे अनुदात्तादा वित्युक्ता। किं तात्पर्यम् एतस्य? अत्र उच्यते तस्मिन् विषये यत् एवमस्ति। अत्र एवमस्ति यत् नोत्तरपदेनुदात्तादाव पृथिवी रुद्र पूषमन्थिषु इति सम्पूर्णं सूत्रं वर्तते। तो अत्र पृथिवी रुद्र पूषमन्थि एतद् वर्जिते अनुदात्तादौ उत्तरपदे परे अत्र किं भवति? युगपत् प्रकृतिभावः भवति अत्र। तो अत्र आचार्यप्रवृत्तिः एतस्य सूत्रद्वारा आचार्यप्रवृत्तिर्ज्ञापयति यद् व्यञ्जनादेः व्यञ्जनान्तस्य यद तत्र सिद्धं भवति यदं नोत्तरपदेनुदात्तौ इत्युक्त्वा अनन्तरम् अपृथिवीरुद्रपूषमन्थिषु इति प्रतिषेधं शास्ति। यतो हि तत्र पृथिवी शब्दः रुद्र शब्दः पूष शब्दः मंथन शब्दः। पृथ्वी शब्दः अत्र व्यञ्जनादिः, रुद्र शब्दः व्यञ्जनादिः, पूष शब्दः अत्र पूषन् इति मथिन इति। तो पूषन् इति व्यञ्जनान्तः, व्यञ्जनादिश्च, मथिन इति व्यञ्जनादिः व्यञ्जनान्तश्च। एवम् एतेषु स्थलेषु निषेधस्य सत्त्वात् एवं ज्ञायते व्यञ्जनादिः यः वर्तते व्यञ्जनान्तो वर्तते तत्रापि स्वरविधानं भवति। अनेन रूपेण अत्र सिद्ध्यति यत्र एवं तर्हि एषा परिभाषा करणीया एव अथवा नवा करणीया। स्वरविधौ व्यञ्जनं विद्यमानं भवति। उच्यते न कर्तव्यः। यदा न क्रियते तर्हि ज्ञानं कथं स्यात्? उच्यते भवत्येषा परिभाषा यदं यतो नावः इति नावः इति प्रतिषेधं शास्ति। अर्थात आचार्यप्रवृत्तिर्ज्ञापयति एषा परिभाषा भवति। यतो नावः इत्यत्र अनावः इति प्रतिषेधः कृतः वर्तते। प्रातौ सत्यां प्रतिषेधः। यदा प्राप्तिरेणास्ति प्रतिषेधः कथं स्यात्? तत्र अनावः इति यः प्रतिषेधः अत्र वर्तते
तेन ज्ञायते यत् स्वरविधौ व्यंजनम अविद्यमान भवति। एवं रूपेण अत्र विचारः संजातः। अद्य अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।